यत्पादपङ्कजरजः परिमार्जितेषु चेतःसु दर्पणतलामलतां गतेषु शब्दार्थसम्पदमुदारतराः स्फुरन्ति विघ्नच्छिदेस्तु भगवान् स गणाधिनाथः। भवन्तो विदन्त्येव यत् काव्यप्रकाशस्य प्रथमे उल्लासे काव्यं यशसेऽर्थकृते व्यवहारविदेशिवीतरक्षतये सद्यः परनिर्वृतये कान्तासम्मिततयोपदेशयुजे इति कारिकया काव्यस्य प्रयोजनं प्रतिपादितम्। एवं वृत्तौ काव्यप्रकाशस्य काव्यस्य वा अधिकारी कः वर्तते इत्यपि सूचितम्। तत्र वृत्तिग्रन्थः कथयति काव्यं यशः करोति कालिदासादीनाम् इव। कालिदासादयः यथा काव्यं कृतवन्तः तेषां यशो वर्तते। यशो लाभाय काव्यं सेवनीयम् इति भावः वर्तते। कालिदासस्य कुलं कालः देशश्च अद्यावधि निश्चितो नास्ति। तथापि कालिदासस्य यत् यशः वर्तते तत्र कारणं काव्यमेव वर्तते। एवं मम्मटानुसारेण श्रूयते यत् धावकनामा कश्चन कविः रत्नावली नाटिकां निर्माय राज्ञे हर्षवर्धनाय दत्तवान्, ततः प्रचुरं धनं प्राप्तवान्। एतेन काव्यात् धनं लभ्यते इति सिद्ध्यति। पुनः काव्यात् अनर्थस्य शिवीतरस्य क्षतिः भवति। यथा आदित्यं भगवन्तं सूर्यं काव्येन स्तुत्वा मयूरभट्टः कुष्ठरोगात् विमुक्तः इति प्रसिद्धिः अस्ति। तामेव प्रसिद्धिम् आदित्यादेः मयूरादीनाम् इव अनर्थनिवारणं काव्यं करोति इति वृत्तिग्रन्थेन प्रतिपादितम्। पुनः काव्यस्य प्रमुखं प्रयोजनं यत् वर्तते रसः, तद्विषये उच्यते कि सकल प्रयोजनमौलीभूतं समनन्तरमेव रसास्वादनसमुद्भूतं विगलित वेद्यान्तरम् आनन्दं करोति। काव्यात् तादृशः आनन्दः जायते यः रसस्य स्थायी भावस्य आस्वादनेन समुद्भूतः भवति। तत्र गतसप्ताहे एतद्विषये प्रतिपादितं रसास्वादनसमुद्भूतम् इत्यत्र अनेकधा समासः व्याख्याकारैः विहितः। रसः आस्वाद्यते अनेन इति रसास्वादनं विभावादि संयोजनं, विभावादीनां संयोगः
तेन रसास्वादनेन समुद्भूतम् आनन्दं काव्यं करोति इत्येषोऽपि अर्थः व्याख्यातः वर्तते। एतादृशम् आनन्दं जनयति यत्र विभावादीनां परामर्शस्तु भवति, किन्तु रसानुकूलाः ये पदार्थाः घटपटादयः न सन्ति तेषां भानम् अस्मिन् आनन्दे न भवति। अतः विगलितवेद्यान्तरम् आनन्दं विगलितवेद्यान्तरम् इति आनन्दस्य विशेषणं प्रदत्तम्। पुनश्च कारिकायां सद्यः इति वर्तते। सद्यः पदस्य व्याख्यानं वर्तते समनन्तरम् एव। काव्यस्य अध्ययनात् भावनात् अनन्तरम् एव आनन्दः यत्र जायते, न तु शास्त्रान्तरेण यथा यागादि पदार्थानां ज्ञानं भवति तदनन्तरं यागादिषु कृतेषु अपूर्वस्य उत्पत्तिः भवति, ततो देहे नष्टे स्वर्गः लभ्यते। अतः तत्र व्यवधानं भवति, किन्तु अत्र व्यवधानं नास्ति। एतदेव बोधयितुं समनन्तरम् इति प्रयुक्तम्। पुनः तत्र कान्तासंमिततया उपदेशयुजे इति यत् कारिकायां वर्तते तस्य विवरणं विधीयते। प्रभुसंमित शब्द प्रधान वेदादि शास्त्रेभ्यः सुहृद संमितार्थ तात्पर्यवत् पुराणादिइतिहासेभ्यः च शब्दार्थयो गुणभावेन रसांगभूतव्यापार प्रवणतया विलक्षणं यत् काव्यं तत् काव्यं करोति इति। अत्र कारिकायां प्रयुक्तं यत् वर्तते काव्यपदं तस्यापि विवरणम् अस्ति। एवं च कान्तासंमिततया काव्यं तत्र कान्तातुल्यम् उक्तं, तेन आकांक्षा उत्थिता किं काव्यं कान्तातुल्यं तर्हि वेदादि शास्त्राणि केन तुल्यानि सन्ति, कः वेदादि शास्त्रेभ्यः काव्यस्य भेदः इत्याकांक्षां शमयितुं वृत्तौ प्रभुसंमित शब्द प्रधान वेदादि शास्त्रेभ्यः इत्यादि उक्तम्। तत्र काव्यपदस्य निर्वचनं कृतं वर्तते। काव्यं लोकोत्तर वर्णना निपुण कवि कर्म। एतत् पूर्वमेव प्रतिपादितं यत् काव्यं योगरूढ़ं पदं वर्तते। कवेः कर्म काव्यं कवि शब्दात् ब्राह्मणादित्वेन स्यै प्रत्ययः भवति कर्मणि। काव्यपदं कवेः सर्वस्य कर्मणः बोधकं नास्ति, अपितु शब्दार्थयुगल रूपं शब्दार्थयुगल विशेषः यत् काव्यं वर्तते तस्य एव बोधकम् अस्ति। अतः योगरूढ़ं पदं वर्तते। काव्यपदस्य निर्वचनं लोकोत्तर वर्णना निपुण कवि कर्म इति पदेन कृतम्। अस्याः पंक्तेः अर्थात् लोकोत्तर वर्णना निपुण कर्म इति पदस्य अनेकधा व्याख्यानं लभ्यते।
इत्येतद्विषयेपि किञ्चित् पूर्वं प्रतिपादितम् आसीत्। अद्य पुनः अत्र विचार्यते लोकात् उत्तरा उत्कृष्टा भवति वर्णना। अत्र वर्णना शब्दार्थः योजना इति पदेनापि योजनम् इति पदेनापि व्याख्यातम्। लोकोत्तरा वर्णना लोकात् शास्त्रान्तरात् उत्कृष्टा यत्र भवति वर्णना विभावादीनां योजना संयोजनं भवति। तत्र विभावादि संयोजने निपुणः यः भवति कविः तस्य कर्म काव्यम् इति अपि व्याख्यातम्। किंच लोकोत्तर वर्णना निपुणं कवि कर्म इत्येषोऽपि विग्रहः अस्य पदस्य कृतो वर्तते। तेन लोकोत्तर वर्णनावत्वम् एवं च निपुणत्वं कविकर्मत्वं चेति अत्र अर्थः संपद्यते। तत्र मधुमती या व्याख्या वर्तते तत्र लिखितम् अस्ति। एवं च काव्यप्रकाशस्य विवरणे लिखितं वर्तते। तत्र अस्ति लोकात् अचमत्कारिणः बोधात् उत्कृष्टा या वर्तते चमत्कारिणी या वर्तते वर्णना बुद्धिः तत्र निपुणं कवि कर्म काव्यम्। एवं अत्र वर्णना शब्दस्य अर्थः विवरणकारेण बुद्धिः बोधः ज्ञानम् इति अर्थः कृतः। तो लोकोत्तरा या वर्णना चमत्कारी यः वर्तते बोधः तस्य तत्र बोधे निपुणं चमत्कारिणः बोधस्य जनकं यत् वर्तते कविकर्म तत् काव्यम्। तत्र विवरणे प्रतिपाद्यते यत् कविकर्मेति योगस्य निर्वचनं वर्तते। कविकर्म इति पदे योगरूढिः अभिधा वर्तते। अतः योगलभ्यस्य अर्थस्य वर्णनम् अस्ति कवेः कर्म इति। काव्यपदं योगरूढम्, अतः तत्र या योगशक्तिः वर्तते तेन कः अर्थः लभ्यते तर्हि तत्र उक्तं कविकर्म इति। किंच पुनः निपुणान्तं काव्यपदरूढार्थस्य निर्वचनं वर्तते। काव्यपदस्य रूढः अर्थः वर्तते चमत्कारिणः बोधस्य जनकं निपुणं यत् कर्म। एवं लोकोत्तर वर्णना इत्यादि पदे वर्णना शब्दस्य अर्थः वर्तते बुद्धिः इत्यपि अर्थः अत्र कृतः वर्तते। पुनश्च अन्या टीका
वर्तते मधुमती, सा मधुमती अपि कथयति लोकोत्तरवर्णनारूपं निपुणं कर्म इत्यर्थः। अत्र ध्वन्यालोकस्य कारिका उद्ध्रियते यत् कवेः कर्म किं भवति, तो वाचकानां च वाच्यानां यदौचित्येन योजनं रसादि विषये नैतत् मुख्यं कर्म महाकवेः। रसानुकूलत्वेन रस रस रसव्यंजकत्वेन शब्दार्थयोः योजनम् एव कवेः कर्म वर्तते। अनुभाव विभावानां वर्णना काव्यमुच्यते इत्यपि प्रतिपादितम् अस्ति व्यक्ति विवेकादौ। तर्हि अत्र वर्णना योजना इति व्यापारः वर्तते। व्यापारः विषयं विना स्वरूपं न लभते, अतः अत्र एतादृश व्यापारस्य विषयो यौ शब्दार्थौ अर्थात रसाभिव्यंजकौ शब्दार्थौ काव्यम् इत्यर्थः काव्यपदार्थस्य अत्र सिद्ध्यति। पुनश्च मधुमत्यामेव यद्वा इति पदेन व्याख्यातम् अस्ति लोकोत्तरवर्णना इति पृथक् कर्तव्यम्, पुनश्च निपुणकवि कर्म इति कर्तव्यम्। तर्हि अत्र निपुणपदार्थः कवेः विशेषणं वर्तते। मधुमत्याः पंक्तिः अस्ति लोकोत्तरवर्णनावत्वं निपुणकविकर्मत्वं चेति लक्षणद्वयम्। लोकोत्तरवर्णना वत भवति काव्यम्। लोकोत्तरवर्णना विशिष्टौ शब्दार्थौ काव्यं निपुणः कविः यत् वर्तते तस्य कर्म अपि तदेव भवति। कवौ निपुणत्वं वर्तते किं, तो रसाभिव्यक्त्यनुकूलत्वम्। मुख्यं कर्म कवेः रसाभिव्यंजनं भवति। शब्दार्थयोजना द्वारा रसाभिव्यंजनम् एव मुख्यं कर्म वर्तते। एवं तर्हि इत्थं वक्तुं शक्यते एकः अर्थः भवति लोकोत्तरा लोकात् उत्कृष्टा चमत्कारिणी या वर्णना बुद्धि ज्ञानम तस्य जनकं कवेः कर्म काव्यम् इति। द्वितीयः अर्थः भवति लोकात् उत्कृष्टा भवति या वर्णना तदवन्तौ शब्दार्थौ काव्यम्। एवं च लोकोत्तरस्य लोकात् उत्तरस्य उत्कृष्टस्य रसस्य या वर्तते वर्णना अभिव्यंजना तत्र निपुणं कवि कर्म काव्यम्
अथवा लोकोत्तरस्य रसस्य वर्णनायाम् अभिव्यञ्जनायां निपुणः यः वर्तते कविः, यतो हि निपुणान्तं विशेषणं भट्टतौतेन कवेः एव स्वीकृतं वर्तते। जीवद्वर्णना निपुणः कविः इत्यादि प्रतिपादितम् अस्ति। यथा प्रज्ञानवनवोन्मेष शालिनी प्रतिभामता तदनुप्राणन जीवद्वर्णना निपुणः कवि। जीवन्ती वर्णना, वर्णनायाः जीवनं वर्तते रसाभिव्यञ्जनम् एव, रसाभिव्यञ्जकत्वम् एव इति वक्तुं शक्यते। इत्थं लोकोत्तर वर्णना निपुण कवि कर्म इति काव्यपदस्य निर्वचनं वर्तते। एतादृशं चमत्कारी वर्णना संपन्नं रसाभिव्यञ्जकं यत् कवि कर्म तत् यत् काव्यं वर्तते, तत् काव्यं करोति। एतत्तु सर्वत्र यशः करोति एतादृशं काव्यम् इत्यत्रापि संयुज्यते। पुनः अत्र काव्यस्य विशेषणं दत्तं अस्ति, विलक्षणं भवति काव्यं, विशिष्टं स्वरूपम् अस्य वर्तते। किंच चमत्कारी विरुद्धं स्वरूपम् एवं च विशिष्टम् उत्कृष्टं स्वरूपं यस्य वर्तते तत् विलक्षणं भवति काव्यम्। तर्हि प्रश्नः भवति, काव्ये विशेषः अथवा विरोधः कस्मात् वर्तते, केभ्यः वर्तते? अत्र विरोधो नाम भिन्नत्वं ग्राह्यं। काव्यं विलक्षणं भवति तर्हि भेदवत् भवति, भिन्नम् अस्ति। किंच विशिष्टलक्षण चमत्कारी स्वरूपं भवति इति विलक्षणपदस्य अर्थः अस्ति। तर्हि वैलक्षण्यं काव्ये कस्मात् वर्तते? काव्ये कान्तासंमितत्वम् अस्ति, किन्तु वेदादिशास्त्राणि यानि सन्ति ते प्रभुसंहितानि सन्ति, किंच शब्दप्रधानानि सन्ति। वेदादिशास्त्रेषु धर्मद्वयम् अत्र निर्दिष्टं वर्तते, प्रभुसंहितत्वं शब्दप्रधानत्वं च। तो प्रभुना राजादिना स्वामिना संहितानि एवं च शब्दप्रधानानि यानि वेदादिशास्त्राणि सन्ति तेभ्यः काव्ये वैलक्षण्यं वर्तते। अत्र वेदादिशास्त्रेषु किं वर्तते? प्रभुसंहितत्वं शब्दप्रधानत्वं च इति विषये विचारः विविधः कृतः वर्तते। तत्र शब्दप्रधानत्वं किम् अस्ति? एतद् वर्तते यत् वेदादि
शास्त्रेषु शब्दस्य परिवर्तनं कर्तुं न शक्यते, पर्याय परिवर्तनं न कर्तुं शक्यते। यथा अग्निमीडे पुरोहितम् इति वेदस्य वाक्यं वर्तते, तत्र अग्निपदस्य स्थाने वह्निपदस्य संयोजनं न कर्तुं शक्यते। अतः यः शब्दः तत्र प्रयुक्तः स एव शब्दः तत्र स्थापनीयः, अन्यथा पर्याय परिवर्तनं विधाय यदि उच्चारणं क्रियते तर्हि अपूर्वस्य उद्भवः पुण्यस्य उद्भवः न भवति। किंच वेदादिशास्त्रेषु क्रमः यः वर्तते पदानां स निश्चितः वर्तते। क्रमविशेषसम्बद्धाः तत्र शब्दाः पदरूपाः शब्दाः भवन्ति। अतएव ईडे अग्निं पुरोहितम् इति क्रमोऽपि तत्र परिवर्तयितुं न शक्यते। एवं निश्चित क्रमवत्वं, शब्दानां निश्चित क्रमवत्वं, पर्याय परिवृत्य सहिष्णुत्वं च शब्द प्राधान्यम वेदादिशास्त्रेषु वर्तते इति अनेके व्याख्यातारः वदन्ति। किंतु उद्योतकारः वदति यत् शब्द प्राधान्यम नाम शब्दस्य यः अर्थः वर्तते स एवार्थः तत्र ग्राह्यः। तत्र उद्योतस्य पंक्तिः अस्ति, शब्द प्रधानत्वं च समीहितार्थ लाभाय अत्यज्यमान मुख्यार्थकत्वम्। अर्थः अस्ति वेदे शब्दस्य मुख्यः एव अर्थः ग्राह्यः। तत्र लक्षणादिना मुख्यार्थस्य त्यागः न कर्तव्यः यथा अन्यत्र लौकिकवाक्येषु भवति। अन्यथा अनेके दृश्यन्ते यत् स्वमतस्य पोषणाय वेद शब्दस्य यः मुख्यार्थः तस्य त्यागं कुर्वन्ति। वेद मंत्राणां भिन्न भिन्न रूपेण अर्थं स्वमत सिद्धये विदधति। अतः मुख्यार्थ मात्र तात्पर्यकत्वं, मुख्यार्थ परत्वम् एव शब्दानां तत्र शब्द प्राधान्यं वर्तते इति उद्योतकारस्य मतं प्रतीयते। स्वलाभाय शब्दस्य मुख्यार्थः तत्र न त्याज्यः। एवं अत्यज्यमान मुख्यार्थकत्वं वेद शब्देषु भवति। न त्यज्यमानाः सन्ति मुख्यार्थाः अभिधेयार्थाः, येषां तादृशाः शब्दाः भवन्ति अत्यज्यमान मुख्यार्थाः।
मुख्यार्थ तात्पर्यवन्तः। तर्हि शब्द प्रधानत्वं नाम अत्यज्यमान मुख्यार्थकत्वम् इति अर्थः शब्द प्रधान शब्दस्य उद्योतकारेण कृतः वर्तते। पूर्वमुक्तम् अपरिवर्त्यमान शब्दकत्वं पर्यायादीनां क्रमस्य च परिवर्तनं तत्र न भवति। प्रभु संमितत्वं किं वर्तते तत्र? तो प्रभु संमितत्वं तत्र वर्तते अपरिवर्त्यमान शब्दकत्वेन। यथा प्रभु भवति राजा, स यदि उपदिशति कि अयं शूरः समरकेसरी शब्देन व्यवहर्तव्यः, तर्हि तत्र समरकेसरी अयम् इत्येव स शूरः व्यवहृतः भवति, न तु समरसिंहः इति केसरी पदस्थाने सिंह शब्दस्य प्रयोगः न वर्तते। किंच इष्टानिष्टानपेक्षोपदेशकत्वम् एव प्रभु संमितत्वं वर्तते। प्रभु यः भवति स केवलम् उपदेशं करोति। एतद् विचार्य स उपदेशं न करोति यत् उपदेश्यः यः वर्तते तस्य एतत् कर्मणि मया यः उपदिश्यते तस्य पालने करणे दुःखं भवेत् अथवा सुखं भवेत्, राजाज्ञा भवति। भवान् एतत् कार्यं करोतु, भवतः इष्टं भवेत् अथवा अनिष्टं भवेत्, कष्टं भवेत् अथवा सुखं भवेत्। तो एवं प्रभुः उपदेशस्य इष्टं अनिष्टं वा अनपेक्ष उपदिशति इति इष्टानिष्टानपेक्षोपदेशकत्वं प्रभुसंमितत्वं वर्तते। अर्थात एतत् कर्तव्यमेव। तो वेदादि शास्त्रेभ्यः यत् उच्यते तत् वस्तुतस्तु इष्ट साधकत्वम् एव भवति, किंतु तत्र दुःखं भवेत् अथवा सुखं भवेत् यागादि करणे संध्यादि उपासने तत्र प्रवृत्तिः कर्तव्या एव इति प्रभु संमितत्वं वर्तते वेदादि शास्त्रेषु। शब्द प्राधान्यं तत्र वर्तते। अतः प्रभु संमित शब्द प्रधान वेदादि शास्त्रेभ्यः वैलक्षण्यम् अत्र काव्ये भवति। पुनश्च कस्मात् वैलक्षण्यं वर्तते? तो सुहित संहितार्थ तात्पर्यवत् पुराणादिइतिहासेभ्यश्चापि विलक्षणं काव्यं भवति, वैलक्षण्यं वर्तते। सुहृद संहितानि सुहृदा तुल्यानि अर्थ तात्पर्यवन्ति। अर्थमात्रे एव तात्पर्यं न तु शब्दमात्रे। तो अर्थ तात्पर्यवन्ति यानि सन्ति पुराणादीनि
अष्टादश पुराणादि अष्टादश पुराणादीनि आदिपदेन स्मृत्यादयः ग्रन्थाः ये सन्ति मनुस्मृत्यादयः एवं इतिहासादयः पुरावृत्तादयः ये सन्ति तर्हि महाभारतादयः तेभ्योऽपि अत्र वैलक्षण्यं काव्ये अत्र वर्तते। अत्र आदिपदेन मन्वादि धर्मशास्त्रादि परिग्रहः वर्तते। अर्थ तात्पर्यकत्वम् अत्र भवति। एतादृक्करणेन एतावत् भवति। अयं पदार्थः अस्य परिणामस्य जनकः। एतावत् बोधः पुराणादितिहासेभ्यः विधीयते। अत्र एतत् इष्टं वर्तते एतत् अनिष्टं वर्तते एतदेव सुहृत् बोधयति मित्रं बोधयति स्वमित्रं कि एतत् भवान् यदि करिष्यति तदा तव इष्टं भविष्यति, एतत् करिष्यति तदा अनिष्टं भविष्यति। एवं इष्टानिष्ट बोधकत्वम् एव तत्र पुराणादिषु सुहृत् संहितत्वं वर्तते। सुहृत् संहितत्वम् एवं इष्टानिष्ट बोधकत्वम् एतत् कर्तव्यमेव इति तात्पर्यं तत्र नास्ति। यथा एकं मित्रम् अपरं मित्रं वदति कि त्वं यस्मिन् मार्गे गच्छसि स मार्गः शिवः नास्ति, तव कल्याणं न करिष्यति, अनेन मार्गेण याहि। एवं केवलम् इष्ट साधनम् उपदिशति, अनिष्ट साधनात् निवारयति। तत्र राजाज्ञा नास्ति यत् भयेन स उपदेश्यः एतत् कुर्यादेव। तो सुहृदा संहितानि अर्थ तात्पर्यवन्ति। अर्थे तात्पर्यं वर्तते येषां तेषां पुराणादि इतिहासानामपि अपेक्षया काव्ये वैलक्षण्यं वर्तते। अत्र केचन व्याख्याकाराः वदन्ति यत् पुराणादीनि यानि सन्ति तानि अपि वस्तुतः शब्दप्रधानानि सन्ति। तत्रापि शब्दानां परिवर्तनं विधातुं न शक्यते। वस्तुतः तानि अपि शब्दप्रधानानि सन्ति। अतएव पौराणिकाः अपि अनेके मन्त्राः भवन्ति यत्र शब्दस्य परिवर्तनं क्रमस्य च परिवर्तनं कर्तुं न शक्यते। यदि पुराणादीनामपि शब्दप्राधान्यं स्वीकरणीयं तर्हि अस्य पदस्य कः अर्थः इति विचारणीयः भवति। तत्र माणिक्यचन्द्रादिना टीकाकारेण प्रतिपादितम्। अत्र पुराणादि इत्यत्र आदिशब्दः यः वर्तते सोऽवयवबोधकः। आदिशब्देन अवयवरूपः अर्थः ग्राह्यः।
तत्पुरुषः अत्र स्वीकरणीयः। तत्र माणिक्यचन्द्रस्य संकेते वर्तते पुराणं मानवो धर्मः, सांगो वेदः चिकित्सितम्, आज्ञासिद्धानि चत्वारि न हन्तव्यानि हेतुभिः। अनेन शब्द प्राधान्यं पुराणस्यापि ध्वनितम्, अतः पुराणादिइतिहासेभ्यः इति आदिशब्दः अवयवार्थः तत्पुरुषवृत्त्या व्याख्येयः। अस्य कथनस्य तात्पर्यं वर्तते यत् सुहृतसंहिताः अर्थतात्पर्यवन्तः पुराणादयः अर्थात पुराणस्य ये अवयवाः सन्ति इतिहासादयः, तेभ्यः काव्ये वैलक्षण्यं वर्तते। यः इतिहासः पुराणादीनाम् अवयवः वर्तते, अर्थात पुराणस्य अवयवः स्यात् अर्थात पुराणानुगुणः पुराणप्रतिकूलः न। अतः यः इतिहासः धूर्तकल्पितः वर्तते, स्वार्थप्रेरणया कल्पितः यः इतिहासः स वस्तुतः सुहृतसंहितः नास्ति। अतएव लिखितं वर्तते यत् ततश्च पुराणस्य शब्दप्राधान्यं तदवयवानाम् इतिहासानाम् अर्थप्राधान्यं च सिद्धम्। पुराणावयव विशेषण विशिष्ट इतिहास ज्ञापनेन धूर्तकल्पितेतिहासानां न अर्थप्राधान्यम्। एवं आदिशब्दः एतत्पक्षे अवयवपरः बोध्यः। पुराणानि हि ब्रह्मणः एव पंचमात्मुखात् निष्पन्नानि प्रमाणभूतानि इति पुराणादौ प्रसिद्धं वर्तते। इत्थम् इष्टस्य अनिष्टस्य च बोधनमात्रं प्रामाणिकेभ्यः इतिहासेभ्यः भवति। इतिहासे एतादृशी घटना जाता, अनेन एतादृश अन्यायः कृतः, अनेन द्रौपद्याः अपमानः कृतः, तस्य अयं परिणामः जातः इति बोधनं तत्र विधत्ते। अर्थबोधने तात्पर्यवत्तया अर्थतात्पर्यवत्वं पुराणादिषु अस्ति। इत्थं वेदादौ शब्दप्रधानत्वं प्रभुसंहितत्वं च धर्मद्वयं वर्तते। एवं इतिहासादौ सुहृत्संहितत्वं अर्थतात्पर्यवत्वं च धर्मः अस्ति। एतद्धर्मद्वयात् विलक्षणधर्मद्वयं तत्र काव्ये भवति। अतएव उच्यते शब्दार्थयोर्गुणभावेन रसांगभूत व्यापार प्रवणतया विलक्षणम्। अत्र उक्तं
शब्दार्थयोः अत्र गुणभावः भवति। कं प्रति रसं प्रति। काव्ये हि शब्दार्थयोः संयोजनं भवति रसाय रसाभिव्यक्तये। अतः अत्र न शब्दस्य प्राधान्यं नापि च अर्थस्य अर्थात् मुख्यार्थस्य प्राधान्यम् अत्र न भवति, अपितु व्यङ्ग्यार्थस्य एव प्राधान्यम्। तत्र वेदादिशास्त्रे मुख्यार्थे तात्पर्यं मुख्यार्थे प्राधान्यं भवति, अत्र तु मुख्यार्थे प्राधान्यं न। अतः उक्तं शब्दार्थयो गुणभावेन। अनेन पदेन उक्तं काव्यलक्षणं सूक्तं काव्यलक्षणं सूचितं यत् गुणीभूत शब्दार्थं काव्यं भवति। रसं प्रति गुणीभूतौ शब्दार्थौ काव्यम् इति सूचितं भवति। तो गुणीभूत शब्दार्थत्वम् इति धर्मः काव्ये भवति। शब्द प्रधानत्वं वेदादिशास्त्रेषु, अर्थ प्रधानत्वम् इतिहासादिषु, एवं च गुणीभूत शब्दार्थत्वं काव्ये भवति। ततश्च गुणीभूत शब्दार्थत्व रूपेण धर्मेण काव्ये भेदः वर्तते, विलक्षणता वर्तते। तो गुणीभूत शब्दार्थत्वम् इति एकः धर्मः। पुनः कस्य प्राधान्यं भवति तर्हि उच्यते काव्ये रस प्राधान्यं भवति। तत्र उच्यते रसांगभूत व्यापार प्रवणतया। रसस्य अंगभूतः व्यंजकः यः वर्तते, रसं प्रति उपायभूतः यः वर्तते व्यापारः, व्यंजनारूपः व्यापारः, तत्रैव प्रवणं तत्रैव प्रवृत्तं भवति काव्यम्। अर्थात् रसांगभूत व्यापारस्य प्राधान्यं भवति काव्ये इति शब्दतः लभ्यते। एवं काव्ये रसाभिव्यंजकत्वं भवति, गुणीभूत शब्दार्थत्वं च भवति। काव्ये व्यंजनायाः प्राधान्यं भवति, शब्दार्थयोः गुणीभावश्च भवति। इत्थं शब्दार्थयोः गुणीभावः व्यंजना व्यंजकत्वं वा इति धर्मद्वयं काव्ये भवति। वेदादिशास्त्रेषु प्रभुसंहितत्वं शब्दप्रधानत्वं भवति। इतिहासादिषु अर्थप्रधानत्वं भवति। अत्र तु व्यंजना व्यापार प्रधानत्वं भवति। इत्थं शब्दार्थयोर्गुणभावेन रसांगभूत व्यापार प्रवणतया इति पदद्वयस्य अर्थः लभ्यते। अत्र पुनः शंका जायते, काव्ये वस्तुतः व्यंजना व्यापारस्य प्राधान्यं नास्ति। व्यंजना वेद्यः यः अर्थः वर्तते, विषयः व्यङ्ग्यार्थः, तस्य व्यङ्ग्यार्थस्य प्राधान्यं भवति।
न तु व्यापारस्य। तर्हि मम्मटेन अत्र व्यापारस्य प्राधान्यं कथं प्रतिपादितम् इति संशयः उदेति। तत्र माणिक्यचन्द्रस्य एवं रूय्यकस्य या वर्तते संकेतव्याख्या, सा वदति यदत्र मम्मटः भट्टनायकस्य वासनया व्यञ्जनाव्यापारस्य प्राधान्यं प्रतिपादयति। भट्टनायकेन व्यापारस्यैव प्राधान्यं प्रतिपादितं काव्ये। भावकत्वभोजकत्वनामानौ द्वौ व्यापारौ तेन स्वीकृतौ। अतः तत्र उक्तं वर्तते शब्दप्राधान्यमाश्रित्य तत्र शास्त्रं पृथक् विदुः। शास्त्रे शब्दप्राधान्यं भवति। अर्थतत्त्वेन युक्ते तु वदन्त्याख्यानमेतयोः आख्यानादौ इतिहासादौ अर्थप्राधान्यं भवति, किन्तु द्वयोर्गुणत्वे व्यापार प्राधान्ये काव्यगीः भवेत्। काव्यम् इति शब्दः कुत्र प्रयुज्यते? यत्र शब्दार्थयोः गुणीभावः एवं च व्यापारस्य प्राधान्यं भवति। शब्दार्थनिष्ठ व्यापार प्राधान्यम, शब्दार्थ व्यापारनिष्ठं प्राधान्यं काव्ये भवति। अतः भट्टनायकस्य संस्कारेण वासनया अत्र मम्मटेन व्यापारस्य प्राधान्यं सूचितं। वस्तुतस्तु पूर्वापरपर्यालोचनेन ज्ञायते यत् व्यापारस्य प्राधान्यं न अपितु रसस्य प्राधान्यं यतेव ये रसस्यांगिनो धर्माः इत्यत्र अंगित्वेन रसस्येव व्यवस्था कृता वर्तते। अतः व्यंग्यं प्रति गुणीभूतौ शब्दार्थौ काव्यम अथवा व्यंजको शब्दार्थौ काव्यम इति काव्य पदार्थः अत्र निश्चीयते। तो रसांगभूत व्यापार प्रवणतया एतत् काव्यं विलक्षणम् अस्ति। एवं काव्ये शब्दार्थयोः गुणभावः व्यंजना व्यापारस्य तद्विषयस्य वस्तुतः व्यंग्यार्थस्य तत्रापि रसस्य च प्राधान्यं काव्ये भवति इति प्रतिपादितम्। एवं न अत्र शब्दप्राधान्यं वर्तते नापि अर्थप्राधान्यं वर्तते। अतः वेदादिशास्त्रेभ्यः पुराणादिइतिहासेभ्यश्च वैलक्षण्यम् अत्र अस्ति। पुनः प्रभुसंहितत्वं धर्मः वेदादिशास्त्रेषु वर्तते। पुराणादिषु तु सुहृदसंहितत्वम् अस्ति, किन्तु अत्र कान्तासंहितत्वं वर्तते। धर्मः अतोपि वैलक्षण्यं वेदादिभ्यः काव्ये सिद्ध्यति। तदेव उच्यते यत् काव्यं लोकोत्तरवर्णानिपुणकविकर्म तत् कान्तेव सरसतापादानेन अभिमुखीकृत्य। एतत् पूर्वमेव प्रतिपादितं यथा कान्ता स्वपतिं यः पति कुमार्गे प्रवृत्तः वर्तते तं पतिं प्रभुवत् न आदेष्टुं शक्नोति
एवं मित्रवत् केवलम इष्टस्य अनिष्टस्य च बोधमात्रम् एव न जनयति, अपितु तं कुमार्गप्रवृत्तं पतिं सुमार्गे आनयति। तत्र शब्देन न वदति व्यञ्जनया स्वचेष्टया, तत्र सरसता स्वकीये उपदेशे कांतया यथा प्रतिपाद्यते, अतः कांता इव सरसतायाः प्रतिपादनेन आपादनेन साधनेन अभिमुखीकृत्य स्वाभिमुखीकृत्य कांता यथा वदति कि त्वं व्यञ्जनया निर्दिशति यत् एतत् कर्तव्यम् एतत् न कर्तव्यम्, तद्वत् अभिमुखीकृत्य रामादिवत् वर्तितव्यं न रावणादिवत् इति उपदेशं च करोति काव्यम्। अत्र रामादिवत् न रावणादिवत् इति रामायण पठनेन प्रबन्धगतः उपदेशः अत्र लभ्यते। एकस्मिन् प्रबन्धे काव्ये महाकाव्ये अनेकानि प्रकरणानि भवन्ति। तेभ्यः प्रकरणेभ्योऽपि व्यञ्जनया सरसतया उपदेशः प्राप्यते। यथा रघुवंशे रघुवंशं यत् काव्यं वर्तते तस्य अन्तिमम् उपदेशं यदि वयं पश्यामः तर्हि भवति तस्यापि रामादिवत् प्रवर्तितव्यं न रावणादिवत् इति। एवं महाराज दिलीपस्य गोसेवारूपं यत् प्रकरणं वर्तते तस्मात् प्रकरणादपि उपदेशः लभ्यते यत् गौः पूज्या यदि वंशवृद्धिः समीक्ष्यते समीह्यते तर्हि गौः पूज्या गोः पूजायाः अतिक्रमेण निर्वंशतायाः आपत्तिः इति गोसेवारूपेण प्रकरणेन लभ्यते। दशरथः मृगया व्यसने सक्तः आसीत्, तर्हि मृगया व्यसनेन पुत्रवियोगः सुलभः भवति। यथा हि मृगया व्यसनेनैव अभिशप्तः अभवत् दशरथः। एवं रघुवंशे अग्निवर्णस्य वर्णनं वर्तते। तेन उपदिश्यते राज्ञा अतिकामिना न भवितव्यम्, अतिकामेन रोगग्रस्तः भवति। इत्थं काव्यस्य प्रकरणविशेषेभ्योऽपि यावन्तः उपदेशाः लभ्यन्ते तावन्तः सर्वे सरसतया एव लभ्यन्ते। रसास्वादनिमग्नः सुकुमारमतिः राजकुमारादिः यः वर्तते स सर्वं जानाति। अग्रे वर्तते कवेः सहृदयस्य च। कवेः सहृदयस्य इत्यनेन यधिकारी निर्दिष्टः। कविः सहृदयं च कवेः सहृदयस्य च करोति इति सर्वथा तत्र काव्ये यतनीयम् इत्यर्थः वर्तते। तत्र यथा योगम् इति पद्यं वर्तते, तो यथा योग्यम् इति अर्थः अस्ति। षट् प्रयोजनानि तत्र प्रतिपादितानि। तत्र यशः, अर्थः, अनर्थस्य निवृत्तिश्च कवेः एव प्रयोजनानि सन्ति। एवं च व्यवहारज्ञानं काव्यात् व्यवहारज्ञानम् उपदेशज्ञानं च सहृदयस्यैव भवति। पुनश्च यतो हि व्यवहारज्ञानं
कविनैव सिद्धं यदि कवि व्यवहारं न जानीयात् तर्हि स्वकाव्ये व्यवहारस्य वर्णनं कथं कुर्यात्। एवं स्वकाव्यात् कवेः कश्चन उपदेशः न लभ्यते और परनिर्वृत्तिः या वर्तते, आनन्दः यः वर्तते स तु सहृदयस्यैव भवति। यदि कस्यचित् कवेः स्वकाव्यात् रसस्य आस्वादः भवति तर्हि तत्र रसास्वादः रसास्वादकाले स सहृदयः एव भवति। किन्तु संप्रदाय प्रकाशिनी एका टीका वर्तते, सा कथयति यशः अर्थः अनर्थक्षतिश्च अविशेषेण द्वयोरपि। काव्यं यः पठति तस्यापि यशः भवति, काव्यपठनादपि अर्थः लभ्यते। काव्यपाठं यः कश्चित् कस्यचित् करोति रघुवंशादीनां पुरस्कारादीन् स लभते। अनर्थक्षतिश्च आदित्यादि स्तवादीनां पाठेन सहृदयस्यापि भवति। यतः संप्रदाय प्रकाशिनी वदति यशः अर्थः अनर्थक्षतिश्च यविशेषेण उभयोः अपि कवेः सहृदयश्चापि भवति। किन्तु भवति व्यवहारः उपदेशश्च पूर्वमेव सिद्धः वर्तते। यतो हि काव्यग्रथनात् प्राक् यदि कवौ व्यवहारज्ञानं न भवेत् तर्हि स तथा काव्यं लेखितुं न शक्नोति। एवं व्यवहारज्ञानं यद् वर्तते कवेः कृते काव्यलेखनाय तत्तु कारणमध्ये काव्यकारणमध्ये प्रविशति इति काव्यकारणप्रसङ्गे तु प्रतिपादितम् एव लोककाव्यशास्त्राद्यवेक्षणात् इति एवम् अस्ति। इत्थं संप्रदाय प्रकाशिनी यशः अर्थम् अनर्थनिवृत्तिं च कवेः अपि प्रयोजनं प्रतिपादयति, सहृदयस्य चापि। उपदेशश्च सहृदयस्यैव, रसास्वादश्च सहृदयस्यैव इति यथायोगम् इति पदस्य अर्थः वर्तते। काव्यप्रकाशे काव्यप्रयोजनस्य यत् प्रकरणं वर्तते तद्विचारितम्।